नमो भगवते वासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ॐ श्रीमहाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः ॐ नमो भगवते महासुदर्शनवासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ओम श्री महाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः ॐ नमो भगवते महासुदर्शनवासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ॐ श्रीमहाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः ॐ नमो भगवते महासुदर्शनवासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ॐ श्रीमहाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः नमो भगवते महासुदर्शनवासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ॐ श्रीमहाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः ॐ नमो भगवते महासुदर्शनवासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ॐ श्री महाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः ॐ नमो भगवते महासुदर्शनवासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ॐ श्रीमहाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः ॐ नमो भगवते महासुदर्शनवासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ॐ श्रीमहाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः नमो भगवते महासुदर्शनवासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ॐ श्रीमहाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः ॐ नमो भगवते महासुदर्शनवासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ॐ श्री महाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः ॐ नमो भगवते महासुदर्शनवासुदेवाय धन्वन्तराय अमृतकलशहस्तस्य सकलभयविनाशाय सर्वरोगनिवारणाय त्रिलोकपतये त्रिलोकनित्यये ॐ श्रीमहाविष्णुस्वरूपा श्रीधन्वन्तरस्वरूपा ॐ श्री श्री औषधचक्रनारायण नमः